नमस्कारः। इदं संसत् टीवी पश्यन्तां सर्वेषाम् अस्माकं कार्यक्रमः ज्ञानसम्बन्धी प्रदर्शनी ज्ञानस्य दर्शनं प्रस्तोता डॉक्टर प्रसूनः। ज्ञानस्य सम्बन्धी प्रदर्शनी संस्कृतस्य सम्बन्धी एव अस्ति। संस्कृतविषये संस्कृतविद्यायां किं कुत्र अस्ति तत् सूत्ररूपेण अत्र स्थापितम् अस्ति। भित्ति उपरि स्थापितम् अस्ति। पोस्टर् इति भवति, तत्र लिखितम् अस्ति। ज्ञानस्य दर्शनं कर्तुम् अत्र आगच्छन्तु सर्वे। कार्यक्रमे मया सह अस्ति डॉक्टर रविदत्त शर्मा महोदय। रविदत्त शर्मा महोदयः अत्रैव दयाल सिंह महाविद्यालये एव प्राध्यापकरूपेण कार्यं करोति। महोदय, भवतः बहु बहु स्वागतम् अत्र। धन्योऽस्मि, धन्यवादः महोदय। एकवारं वदतु चेत् यत् प्रदर्शनी अस्ति तस्य महत्त्वः कः अस्ति? सर्वप्रथमं सर्वेषां स्वागतं भवतामत्र। पुनः अस्माकं संस्कृतभारती देहलीप्रान्तः पुनश्च दयालसिंहसान्ध्यमहाविद्यालयः इत्यनयोः संयोजनेन अत्र अस्माकम् एषा प्रदर्शनी जायमाना वर्तते। प्रदर्शनी वस्तुतः प्रदर्शनार्थम् एतदस्ति। अस्माकं विद्यार्थिनः ये संस्कृतविषये रुचिमन्तः इतोपि भवेयुः, ये केचन सम्भाषमाणाः सन्ति, सम्भाषणं कुर्वन्ति, तेषाम् इतोपि रुचिवर्धनं स्यादिति कृत्वा वयं प्रदर्शनार्थं पुनश्च ये अन्यविषयकाः शिक्षकाः सन्ति तेपि अत्र एतत् सर्वं पश्येयुः, कथं संस्कृतेन यानि वस्तूनि सन्ति तेषां किं नाम भवति, कानि संस्कृतमाध्यमेन सरलरोचकपुस्तकानि सन्ति, पुनश्च विज्ञानस्य कानि सूत्राणि अस्माकं शास्त्रेषु विद्यन्ते इति सर्वं दर्शनार्थं पुनः प्रदर्शनार्थञ्च एषा प्रदर्शनी आयोजिता वर्तते महोदय। भवतः स्वरूपं किञ्चित् भिन्नम्। अहं चिन्तयामि दिव्याङ्ग एकः शब्दः आगच्छति किल, किन्तु दिव्याङ्गता तत्र भवतः प्रगत्याः बाधकः नास्ति, किमपि बाधा नास्ति। सम्यक् रूपेण भवन्तः संस्कृतं वदन्ति चेत् जनाः पश्यन्ति आश्चर्यं वत् इति कथं वदति ते, तो ईशकृपा अद्भुतम् अस्ति। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं तत्कृत्वा तमहं वन्दे परमानन्दमाधवं, तथा अस्ति। अनन्तरम् एतस्य प्रदर्शन्याः आयोजनं कृत्वा अद्भुत एकं कार्यं भवन्तः कृतवन्तः। एकवारं वदति चेत् के जनाः अत्र सन्ति यत् संस्कृतप्रदर्शन्याः लाभार्थिनः सन्ति? बहु उत्तमं महोदयः भवान् पृष्टवान्। कथं, यतोहि प्रदर्शनी तु अस्ति, किन्तु प्रदर्शनीं ये दर्शकाः सन्ति ते यदि न भवन्ति चेत् प्रदर्शन्याः अपि को लाभः। अतः प्रदर्शन्याम् अस्माकम् अनेके विद्यार्थिनः, यतोहि एषा प्रदर्शनी अस्ति, एषा वस्तुतः अस्माकं रजनीगन्धा इति वार्षिकोत्सवः अस्माकं महाविद्यालयस्य अस्य अङ्गभूता एषा वर्तते। अस्तु, महाविद्यालये इदानीं कार्यक्रमः प्रचलति रजनीगन्धा। कार्यक्रमे एव एतस्य समायोजनं भवान् कृतवान्, बहु उत्तमम्। अग्रे वदतु। आं महोदय। तर्हि अत्र केवलम् अस्माकं यः सान्ध्यमहाविद्यालयः दयालसिंहसान्ध्यमहाविद्यालयः एतस्य एव विद्यार्थिनः न सन्ति महोदय। अन्येपि ये बहवः महाविद्यालयाः दिल्लीविश्वविद्यालय अन्तर्गताः पुनश्च अन्येपि ये विश्वविद्यालयाः देहल्यां भवन्ति ततः बहवः छात्राः आगच्छन्ति। प्रतिदिनं सहस्रशः छात्राः अत्र दर्शनार्थम् आगच्छन्ति। अत्र द्रष्टुं वा? ओम् ओम्। सहस्रजनाः आगच्छन्ति, छात्राः आगच्छन्ति, विद्यार्थिनः आगच्छन्ति अत्र। अस्तु, पुनश्च ये अत्र शिक्षकाः तेपि संस्कृतं प्रति अन्यविषयकाः ये शिक्षकाः
तेपि संस्कृतं प्रति अत्यन्तं रुचिमन्तः दृश्यन्ते एतत् सर्वमपि दृष्ट्वा कि कथम् अत्र संस्कृतं केवलम् अस्माकं पौराणिक ये विषयाः अथवा ये प्राचीनविषयाः तत् सम्बद्धमेव नास्ति। वस्तुतः आधुनिकं यद् विज्ञानमस्ति तदपि संस्कृतेन एव वर्तते। तस्यापि प्रदर्शनम् इदानीं भवन्तः परितः यदि द्रक्ष्यन्ति तर्हि सर्वत्रापि बहुमूल्यानि रत्नानि यथा अत्र बहुविविधानि चित्राणि सन्ति। कथं ते चित्राणि सन्ति केवलं फलके एव स्थापितमेव। तर्हि वदन्ति यत् बालः पश्यन्ति लिङ्गं, मध्यम बुद्धि विचारयति वृत्तम, किन्तु बुद्धिमत्ताः जनाः ते आगमं पश्यन्ति। अत्र सूत्राणि सन्ति, निहितार्थः कथं गूढविषयाः सन्ति, एतस्य विषये एकवारं वदतु। सत्यमेव महोदय, एतद् बहु उचितं भवान् उक्तवान्। ये बालबुद्धिः सन्ति ते तु केवलं पोस्टर् इति अस्ति। सत्यं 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 सत्यं। पुनः अत्र यानि रत्नानि सन्ति, कथं संस्कृते विज्ञानं, विज्ञानस्य अनेके विषयाः, यत् कृत्रिमवर्षणम्, अद्यत्वे देहल्यां कृत्रिमवर्षणस्य उदाहरणार्थं कृत्रिमवर्षणस्य कत्र वार्तालापः चलति, तर्हि संस्कृतभाषायां तत्र वाजसनेयीसंहितायां शास्त्रे कृत्रिमवर्षणस्य तत्र अस्माकं सूत्राणि विद्यन्ते। सङ्गीतशास्त्रं भवतु वा, विमानशास्त्रं भवतु वा, वनस्पतिशास्त्रं भवतु वा, अथवा अनेकविधानि विज्ञानानि भवन्तु वा, तत्सर्वमपि अस्माकं संस्कृतभाषायां शास्त्रेषु, वेदेषु, पुराणेषु, आगमेषु निहितमेव वर्तते महोदय। सत्यमेव, विज्ञानस्य प्रति तु महाभारते अपि अस्ति यत् जनकमहोदयः अष्टावक्रेण सह एकवारं सम्भाषणं करोति चेत् जनकः वदति, पश्यति एकवारं वाज एक तत् पतति आकाशतः, कस्मिंश्चित् गृहे पतति चेत् किं भवति? अष्टावक्रः वदति, नैव, अस्माकं गृहे तु नैव, भवतः गृहे तु नैव, शत्रवः गृहे अपि न भवेत् इति। किमर्थं? ते विद्युतः सन्ति, विद्युत् मेघतः आगच्छति इति तत्र वर्णनम् अस्ति। विद्युत् कथं भवति इति महाभारते वर्णनम् अस्ति। सत्यमेव, विज्ञानस्य तु तैत्तिरीयसंहितायां दिक्यन्त्रम् आवश्यकं, वाक्यन्त्रम् आवश्यकं, तथा यन्त्राणि बहुविधयन्त्राणि तत्र वर्णनानि सन्ति। अस्तु, तर्हि कथम् एतत् सर्वं जनानां कृते आवश्यकं? वस्तुतः महोदय, यदा अस्माकम् अद्यत्वे विज्ञानस्य ये विषयाः तेषां प्रायः प्रत्येकं युगे आवश्यकता भवति। अनेकानि शोधकार्याणि भवन्ति येन जनानां सौकर्यं स्यात्, जनाः किञ्चित् सुविधायुक्ताः भवेयुः। तदर्थं विज्ञानं सर्वदैव प्रत्येकं युगे कार्यं करोति। अस्मिन् युगे यथा AI इति वदन्ति वयं, AI युगः वर्तते, आर्टिफिशियल् इण्टेलिजेन्स् इति उक्त्वा यदा वयं वार्तालापं कुर्मः तर्हि अस्मिन् युगे वयं संस्कृतस्य सम्बन्धं कथं प्रतिपादयामः इति, यतोहि वयं संस्कृत अनुरागिणः, वयं संस्कृतनिष्ठाः बन्धवः, कार्यकर्तारः, अस्माकमेव एतत् दायित्वं यत् जनं प्रति एतस्य कथं नयनं भवतु, कथम् एतत् गृहं गृहं गच्छेत्, जनभाषा लोकभाषायाम् एतत् सर्वम् आगच्छेत्, यत् कथं विज्ञानस्य अनेकानि सूत्राणि अस्माकं संस्कृतभाषायां, देवभाषायां, गीर्वाणभाषायां सन्ति इति एव। सामान्यतया जनाः यदि कैरियर् आदि किमपि चर्चा कुर्वन्ति चेत् फिजिक्स्, केमिस्ट्री, बायोलॉजी, सैन्स्, मैथमेटिक्स्, भवन्तः संस्कृतं किमर्थं पठितवन्तः? संस्कृतमेव किमर्थं? तद् किं टर्निङ्ग् पायिण्ट् आसीत्? थ्रेशोल्ड् फ्रीक्वेन्सी वदति जनाः। सत्यं सत्यम्, आमां तथा कुत्र किम् आसीत् एतद् यत् भवान् संस्कृतम् एव पठितवान्? वस्तुतः यः कोऽपि जनः आत्मविषये किञ्चिदपि चिन्तनं करोति, सः नित्यम् आवश्यकरूपेण अनिवार्यतया संस्कृतं पठिष्यति एव। यतोहि संस्कृतं केवलं लोकभाषा इति नास्ति। संस्कृतम् अन्याः यथा भाषाः सन्ति तर्हि अन्या भाषावत् संस्कृतमपि एका भाषा सत्यं, किन्तु एषा आत्मभाषा अपि अस्ति। अस्माकम् आत्मना सम्बद्धा या भाषा एषा संस्कृतभाषा। तर्हि मम विषये भवन्तः पृष्टवन्तः, कथं भवन्तः अत्र संस्कृतविषयं प्रति आगताः। वस्तुतः पूर्वमेव किञ्चित् प्रभुकृपया, पुनः गुरूणां कृपया, मातृपितृचरणानां कृपया, पुनश्च भवादृशाणाम् अन्येषां सुहृदानां कृपया वयं संस्कृतं प्रति
समागताः पुनश्च संस्कृतस्य सरस्वती मातुः कृपया एव एतत् सर्वं सम्भवति इति अहं चिन्तयामि महोदय। सत्यमेव पाणिनि महाराज सः अपि गणितज्ञः आसीत्, बहु उत्तमः छात्रः आसीत्, किन्तु अग्रे गत्वा सः चिन्तितवान् गणिते किमस्ति, संस्कृतम् एव सम्यक्। अनन्तरं सः संस्कृतम् एव पठितवान् सः। संस्कृतस्य सम्बन्धी प्रदर्शनी अस्ति चेत् दयालसिंह महाविद्यालयस्य प्राचार्या कथं न आगच्छति अत्र? पश्यन्तु, अत्र अस्ति प्रोफेसर् भावना पाण्डे, सा प्राचार्या अस्ति दयालसिंह महाविद्यालयस्य। मम नाम, सापि संस्कृतं वदति, मम नाम प्रसूनः, भवत्याः नाम किम्? मम नाम भावना पाण्डे। अहं संसदतः आगतवान्, संसदि एव कार्यं करोमि। भवती कुत्र कार्यं करोति? अहं दयालसिंह सान्ध्य महाविद्यालये कार्यं करोति। तो तर्हि भवत्याः महाविद्यालये एषा प्रदर्शनी अस्ति, भवती किं चिन्तयति? वदतु। अत्र भारतीय ज्ञान परंपरा विज्ञान वस्तु पुस्तक मेला करे छे प्रदर्शनी अस्ति। अहम् अतीत प्रसन्न अस्मि। सर्वे विद्यार्थी विद्यालये शिक्षका आनन्दं कुर्वन्ति। संस्कृति संगम अत्र अस्ति। बहु बहु धन्यवाद। संस्कृतस्य प्रदर्शनी अत्र प्रचलति। प्रोफेसर् दयालसिंह पवार महोदयः लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयतः अत्र आगतः। भवतः स्वागतम् अत्र। धन्यवादः। एकवारं संस्कृतस्य प्रदर्शनी ज्ञान दर्शनं विषये वदतु। यदा व्यासमहोदयः अपि उक्तवान् यत् अहं बहु लिखितवान्, ब्रह्मा महोदय बहु लिखितवान्, किं करणीयं मया, को न पठति, कोऽपि न जानाति, कोऽपि श्रोतुं न इच्छति, किं करणीयं? ब्रह्मा उक्तवान् प्रदर्शनं करोतु, लिखतु, गणेशम् आह्वयतु, तस्य प्रिण्टिङ्ग् प्रेस् अस्ति, तत्र गत्वा वदतु। ते उक्तवन्तः, महाभारतस्य पूर्णकलेवरः आगतः, ज्ञानस्य दर्शनम् आवश्यकम्। एतस्य विषये एकवारं वदतु। वस्तुतः यदि किमपि वयं कथयामः तो सावहितं सावधानतया छात्राः अन्ये च केचनापि अधिकं न श्रोतुं शक्नुवन्ति। यदा तेषां यदा यत्किञ्चिदपि वयं कथयामः, यत्किञ्चिदपि ज्ञानस्य स्रोतः अस्माकं पार्श्वे वर्तते, तस्य प्रदर्शनं भवति चेत् तस्य प्रदर्शनेन जनाः मन्ये आकृष्टाः भवन्ति। ते वस्तुतः कस्यापि वस्तुनः साक्षात्कारं यदा कुर्वन्ति तदा तेषां मनसि यत्किञ्चिदपि वयं कथयामः, ज्ञानस्य साक्षात् स्वरूपं दृष्ट्वा तेषां मनसि किमपि तद्विषये आकर्षणं जिज्ञासा वा जागर्ति। यथा अहं स्मरामि, भवान् सम्यक् कवि अपि अस्ति। पङ्क्तिद्वयं यदि वदति चेत् एतस्य सम्बन्धी अथवा अन्य, बहु उत्तमं भवति। वस्तुतः अद्य अत्र अस्मिन् महाविद्यालये उत्सवः, महान् उत्सवः प्रचलति। तत्कारणात् तत्र काश्चन पङ्क्तयः तदस्माभिः स्मर्यन्ते। बहु उत्तमं, बहु उत्तमं, वदन्तु। तद् चायपानविषये किमपि मम मनसि चायमपि आगच्छति, अनन्तरं पूर्वं वदतु। तो अहो बन्धवो लब्धव्यसनोऽस्मि जातः, कथयन्तु पार्श्वे भवेच्चेन्निदानं, प्रबुद्धे प्रभाते च शयनेऽपि रात्रौ लभे चाय चषकं लभे चायपानम्। अद्भुतम्, अद्भुतम्। बहुक्तेन किं तन्मदेको विचारो, द्वितीयं गृहं चायशालां हि मन्ये, सुगोष्ठीषु धन्या प्रिया जाय गोष्ठी, विना चायपानं तु गोष्ठीं न मन्ये। और किमाधृत्य जीवन्ति ते जीवलोके, प्रियं नास्ति येषामिदं चायपानं, प्रबुद्धे प्रभाते च शयनेऽपि रात्रौ लभे चाय चषकं भवेत् चायपानम्। बहु उत्तमं, बहु उत्तमं, बहु उत्तमं। संस्कृतस्य ज्ञानसम्बन्धी, साहित्यसम्बन्धी किञ्चित् वर्णनं करोति चेत्? वस्तुतः यत्किमपि नूतनं साहित्यं वर्तते, सत्यं
तस्य साहित्यस्य मूलं यदि तस्य साहित्यस्य पूर्ववर्ती किञ्चिदपि अस्ति तर्हि संस्कृतसाहित्यमेव वर्तते। वस्तुतः अस्माकं महाभारतादिषु ग्रन्थेषु इदं दृष्ट्वा एव सर्वे कथयन्ति यन्न भारते तन्न भारते। यन्न भारते यत् महाभारते नास्ति तद् भारतेपि नास्ति। वस्तुतः साहित्यं वस्तुतः वयं संहितत्रयं मन्यामहे। यत् ब्रह्मसंहितं भवति वेदः, तस्य वेदस्य वाक्यं तु सर्वैः बाध्यो भूत्वा सर्वैः गृह्यते। परं पुराणं मित्रसंहितं भवति, परं साहित्यं यद् भवति तत् कान्तासंहितं भवति। यथा कान्ता उपदिशति तर्हि तस्य स्वीकारं सर्वं मनसा कुर्वन्ति। प्रियजनस्य किमपि वक्तव्यं सर्वे मनसा स्वीकुर्वन्ति, तत्र बाध्यता नास्ति। तर्हि मनसः चिन्तनं तत्र अनुकूलं चिन्तनं भवति। तेनैव माध्यमेन साहित्यं यत्किञ्चिदपि सत्यं भवति, किमपि शिवं भवति, यत्किमपि सुन्दरं भवति। विज्ञानं भवति तत्र केवलं सत्यस्य दर्शनं भवति, शिवस्य दर्शनम् अपि भवितुमर्हति। अन्ये केचन विषयाः भवन्ति, तत्र शिवस्य दर्शनं भवितुमर्हति, क्वचित् सत्यस्य दर्शनं न भवति। परं साहित्यं तादृशं भवति यत्र सत्यमपि भवति, शिवमपि भवति, सुन्दरमपि भवति। भवतः बहु बहु धन्यवादः। सत्यं सुन्दरं भवति। भवतः बहु बहु धन्यवादः, भवान् अत्र आगतः। धन्यवादः, भूयांसो धन्यवादः। संस्कृत संबंधी प्रदर्शनी अस्ति दयाल सिंह महाविद्यालये देल्ही नगरे। अस्तु, पश्यामः किम् अस्ति, कथम् अस्ति, किं वर्तते प्रदर्शन्यां। महोदय, भवतः नाम किम्? मम नाम सञ्जीवः अस्ति। अहं दयाल सिंह सान्धमहाविद्यालये संस्कृतस्य अध्यापकः अस्मि। अत्र रसस्य वर्णनम् अस्ति। न हि रसादृते कश्चिदर्थः परवर्तते, तत्र विभावानुभाव व्यभिचारी भाव संयोगाद्र रसनिष्पत्ति। अष्टरसाः सन्ति। सिंगार, हास्य, करुण, रौद्रवीरः, भयानकः। श्यामो भवति सिंगारः, सितो हास्यः प्रकृतितः, कपोतः करुणश्चैव, रक्तो रौद्रः प्रकृतितः। महोदय, भवतः नाम किम्? मम नाम सौरभः। अस्तु, किं प्रदर्शयति भवान्? इदानीम् अहं वाल्मीकि शास्त्रस्य श्लोकः भवान् अयि भो भवान् सर्वे जनाः द्रष्टुं शक्यन्ते। अत्र बहवः अस्माकं प्रदर्शनी मध्ये चित्राणि सन्ति। अत्र भवान् पश्यतु, वाल्मीकि शास्त्रतः अत्र भवान् द्रष्टुं शक्यन्ते। बहवः वनस्पति औषधयः सन्ति अत्र। अनन्तरमपि चिकित्साशास्त्रस्य मध्ये बहु सुन्दरं श्लोकानि अत्र सन्ति। भवान् द्रष्टुं शक्यन्ते। अतिस्थूलजटायाः स्यूतास्तासां गृहतो बुधैः, बहूनि श्लोकानि सन्ति। अनन्तरमपि पश्यतु, वनस्पतिशास्त्रस्य अपि च श्लोकाः वर्तन्ते अत्र। किं सुगन्धिद्रव्याणि सन्ति अस्माकं शास्त्रमध्ये, भवान् द्रष्टुं शक्यन्ते। अस्तु, एतत् सर्वम् अस्माकं शास्त्रे एव अस्ति। आम्। अस्तु, एतत् किं? वृक्षः सुन सकते हैं इति हिंदी भाषायां लिखितमस्ति। किं वृक्षाः शृण्वन्ति वा? आम्। अस्तु, अस्माकं साहित्ये कालिदास किम् उक्तवान्? यदा शकुन्तला अस्माकं गृहेषु गतवती, भवान् पश्यतु, सः वृक्षतः आज्ञा प्राप्त्वा सा गतवती। कालिदास अस्माकम् अभिज्ञान शाकुन्तले प्रदर्शनं कृतवान्। भवान् तत्र पठितुं शक्यन्ते तत्र। भवतः नाम किम्? मम नाम जयदेवः। किं दर्शयति भवान् अत्र? अत्र विज्ञानविषयस्य प्रदर्शनी वर्तते। भवन्तः पश्यन्तु, अस्माकं पुरातनज्ञानविज्ञानस्य कीदृशी स्थितिः आसीत् पश्यन्तु। वृक्ष सुन सकते हैं, वृक्षाः अपि श्रवणं कुर्वन्ति। आधुनिकविज्ञानं यत् वदति तस्य विषये अस्माकं ऋषयः महाभारतम् इत्यस्य शान्तिपर्व इत्यस्मिन् पूर्वमेव लिखितमस्ति। अग्रे यदि वयं पश्यामः चेत् बृहत् संहिता वर्तते। तत्र भूजल होने के संकेत, यथा अधुना ग्रीष्म ऋतुः आगच्छति,
तो देशस्य बहुषु भागेषु जलस्य न्यूनता भवति, तर्हि धरायां कुत्र जलम् अस्ति कुत्र जलं नास्ति एतस्य विषये अस्माकं संस्कृतग्रन्थेषु वनस्पतिशास्त्रे लिखितं वर्तते। एवमेव अग्रे अस्ति भूमिका अपत्रिणन्, अर्थात् अस्माकं जलविषये एते वदन्ति कृषकाः यदि स्वक्षेत्रे यत् ग्रासं भवति तस्य उत्खननं यदि कुर्वन्ति चेत् तस्य यत् फसल भवति सा द्विगुणितं शस्यः कृते एतत् सर्वमस्ति। अस्तु महोदय, बहु बहु धन्यवादः। धन्यवादः भवतामपि बहु बहु धन्यवादः। अत्र पुस्तकानि अपि सन्ति, बहु पुस्तकानि सन्ति संस्कृतसम्बन्धी, संस्कृत ज्ञातुं पुस्तकानि सम्बन्धी। भवती वदति वा? अहं वदिष्यामि। भवत्याः नाम किं? मम नाम सौम्या। किं वदति एकवारं वदतु। अत्र पुस्तकानि सन्ति। अत्र पुस्तकानि लघुबालानां कृते अपि अस्ति, ज्येष्ठानां कृते अपि सन्ति। लघुबालानां कृते अत्र यदा विद्यालयमध्ये किं चलति, महोदया केवल पाठयति, बालः केवल रटनं करोति। अत्र किम् अस्ति, यथा कथं पाठनीयं, चित्र अपि अस्ति, लिखितमपि अस्ति। यदि शिक्षिका न पाठितवती तदनन्तरं बालाः ज्ञानं कर्तुं शक्नोति कि किं लिखितम् अस्ति। अत्र गीताप्रवेशः अस्ति। अत्र किम् अस्ति, अस्माकं सङ्घटनस्य रचना अस्ति। अत्र किं करणीयं, गीताप्रवेश भगवद्गीता सम्बन्धी वदति वा? भगवान् कृष्णस्य गीता? अस्तु अस्तु, वदतु वदतु। अस्माकं सङ्घटनस्य एका रचना अस्ति। अत्र किं करणीयम्, अत्र संस्कृत अनुवादः करणीयः। जनाः भगवद्गीतापुस्तकानि पठन्ति, परन्तु तत्र आङ्ग्लमाध्यमेन या हिन्दीमाध्यमेन पठन्ति, परन्तु अत्र किम् अस्ति, अत्र संस्कृतेन माध्यमेन लिखितमस्ति, अनुवादः अपि और श्लोकः अपि च। अत्र पश्यतु, अत्र यथा लघुबालानां कृते रात्रौ काले अम्बा जनकः किं कुर्वन्ति, कथाः श्रावयन्ति। अत्र संस्कृतेन कथाः अपि सन्ति, पञ्चतन्त्र कथा। अत्र किं सन्ति पश्यन्तु। काकस्य उपायः, यथा सर्वे जानन्ति कि पिपासिता काकः, अथ्रस्टी क्रो, वयं सर्वे श्रुतवन्तः, परन्तु आङ्ग्लभाषामाध्यमेन हिन्दीमाध्यमेन। अत्र संस्कृतेन अपि सन्ति। महोदय, अस्माकं पार्श्वे पुस्तकानि सन्ति, यथा एतदस्ति गेयगीतमञ्जरी। अत्र सम्यक् गीतम् अस्ति, यथा मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं पठत संस्कृतं वदत संस्कृतम् इत्युक्ते अत्र बहूनि गीतानि सन्ति। बालकाः अपि पठन्ति, ज्येष्ठाः अपि गायन्ति। अत्र शताधिकं गीतानि सन्ति, भवन्तः अपि द्रष्टुं शक्नुवन्ति। पुनः महोदय, अत्र अस्ति अस्माकं कारकं, यथा वयं पठामः तो नवकारकम् अस्ति। एतत् सर्वं संस्कृतमाध्यमेन लिखितम् अस्ति। जनाः हिन्दीं पठन्ति, हिन्द्यां माध्यमेन पठन्ति। पुनः यथा आङ्ग्लभाषा अस्ति तो पुनः आङ्ग्लभाषया पठन्ति, परन्तु अस्माकं संस्कृतं जनाः हिन्दीभाषया पठन्ति। परन्तु वयं किम्, अत्र संस्कृतं संस्कृतमाध्यमेन पाठयामः। पुनः महोदय, अत्र बहूनि पुस्तकानि सन्ति। विभक्तिवल्लरी अस्ति, अत्र हिन्दी संस्कृत शब्दकोशः अपि सन्ति। यदि वयं न जानीमः एतस्य कः अर्थः, एतत् सर्वं लिखितमस्ति। पुनः महोदय, अत्र अस्ति भाषाप्रवेशः प्रथमभागः। यथा अत्र चित्ररूपेण लिखितमस्ति, मम नाम रोहितः भवतः नाम किम्। सत्यवान् महोदयः बहु दक्षः आसीत् चित्रकथ एतत् सम्बन्धी, अतः एव चित्रकथ रूपेण अस्ति वा? आङ्ग्लभाषायां वदन्ति पिक्चरस्क व्यू, तथैव वा? अस्तु, अत्र वदतु संस्कृतम् एतत् किमस्ति? एतत् महोदय लघुपुस्तकम् अस्ति। अत्र वयं यथा पठामः, प्रातः किं वक्तव्यं, सन्ध्याकाले किं वक्तव्यं, पुनः रात्रिकाले किं वक्तव्यं। यथा वयं वदामः नमो नमः, नमस्कारः, अत्र सरलतया लिखितं सर्वम् अस्ति। मम नाम रोहितः, पुनः प्रातः यदि किमपि वयं शुरू कुर्मः तो धन्यवादः, स्वागतं, नमो नमः, नमस्कारः, शुभरात्रिः, शुभमध्याह्नम्, एतत् सर्वं लिखितम् अस्ति। एतस्य मूल्यमपि अधिकं नास्ति, केवल 5 रूप्यकाणि। अस्तु महोदयः। आं महोदय। जनाः वदन्ति पुस्तकानि सर्वश्रेष्ठमित्राणि, अतः अत्र संस्कृतिं ज्ञातुं संस्कृतं यदि ज्ञातुम् इच्छति, संस्कृतं वक्तुम् इच्छति, संस्कृतं पठितुम् इच्छति, अत्र आगच्छतु। लघु लघु पुस्तकानि सन्ति, पुस्तकं
पठतु, संस्कृतं गायतु, सम्यक् भवतु, भारतस्य जयं भवतु। अत्र बहूनि वस्तूनि सन्ति, गृहस्य उपयोगार्थम् अपि अस्ति, अन्यान्य उपयोग कर्तुमपि वस्तूनि सन्ति। अत्र अहम् एकवारं पश्यामः किम् अस्ति अत्र। भवत्याः नाम किम्? मम नाम राधा अस्ति। अत्र किं स्थापितम् अस्ति? अत्र बहूनि वस्तूनि सन्ति। ये उदाहरणार्थं एषः अस्ति चषकः, मिक्रः, एकनिमेषः महोदय, पुनः मकरः, तालः, ये द्वारं कृते अस्ति न, यदि चोरः भविष्यति तर्हि रक्षणार्थं तालः भविष्यति। दन्तकूर्चा, प्रातःकाले कृते दन्तकूर्चा भविष्यति। बालिकानां कृते नखरागा, ये बहु रोचते। नखरागा अस्ति, दर्पणः अस्ति, अत्र चमसः अपि अस्ति, चमसः अपि अत्र अस्ति, ये कच्छपः अत्र अस्ति। अत्र बहूनि वस्तूनि सन्ति। दर्पणस्य एव वदन्ति जनाः, लोचनाभ्यां विहीनस्य दर्पणं किं करिष्यति। पश्यतु, एतत् सर्वम् अत्र बहु उपयोगार्थमस्ति। भवत्याः नाम किम्? मम नाम सोनिया अस्ति। वदतु। इदानीम् अहं दर्शयामि शोधिनी। एतत् शोधिनी आटा छालने वाली, हस्तधरः, घर्षणी, वेणी अपि अस्ति। वेणी यथा अहं उपयोग करोमि। वल्ली, एतत् सर्पः आगच्छति यदा एतत् मङ्गलसूत्रम्। अत्र फलानि अपि सन्ति। फलानि नामः अपि अस्ति, आम्रं, नारङ्गं, द्राक्षफलम्, एतत् अपि। मम नाम मनीषा। अत्र वाहनानि सन्ति। तर्हि पश्यतु, मेट्रो यानम्, इदानीं वयं मेट्रो यानमपि प्रयोगं करोमि अधुना। रेलयानम्, अहं रेलयानेन ग्रामं गच्छामि। किम् अस्ति? डिण्डिमः, एवमेवं वादनं भवति। अत्र किम् अस्ति? वायुयानं। वायुयानेन अहं कुत्र? अमेरिकादेशे गमिष्यामि। अत्र अस्ति कारयानम्। अत्र अस्ति किं? ट्रेक्टर् यानं। ट्रेक्टर् जानाति खलु, खेतमे तत्र भवति। तर्हि एतत् अस्ति भ्राष्ट्रम्। अत्र रोटिकामपि पाचयति। सर्वं कार्यं करोतु, किन्तु भोजनं न लभ्यते चेत् अतः एव वस्तूनि सन्ति। एतद् पश्यतु, अतः अत्र एतेषां पश्यन्तु सर्वे, बहूनि वस्तूनि सन्ति, फलानि सन्ति, वाहनानि सन्ति, अन्य वस्तूनि अपि सन्ति। यत्र गृहस्य कार्यार्थे अपि अस्ति, बहिर्कार्यार्थे अपि अस्ति। सम्यक् रूपेण एते पाठितवत्यः। अतः सर्वेषां कृते बहु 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 धन्यवादः। अस्तु। प्रदर्शनी प्रस्तुता अत्र। बहु सम्यक् रूपेण जनाः वर्णनं कृतवन्तः। अस्मिन् कार्यक्रमे एतावदेव। पुनर्मिलामः। धन्यवादः। संसद टीवी के और भी प्रोग्राम्स देखने के लिए सब्सक्राइब करें हमारा YouTube चैनल और हाँ, इन्हें लाइक और शेयर करना ना भूलें।